नमस्कार मित्राणि, शुभसन्ध्या। यदा कदापि वयं संस्कृतभाषया लिखामः तदा अस्माकं सामान्यत्रुटयः भवन्ति। अतः तादृशानां सामान्यत्रुटीनां संशोधनार्थम् अद्य अस्मिन् सत्रे वयम् अस्माकं लेखनकौशलस्य विकासं कुर्मः। पूर्वस्मिन् वीडियो मध्ये अहं महलन्त पुनश्च अनुस्वारस्य वाक्ये कथं प्रयोगं करणीयं तस्मिन् विषये उक्तवान्। अस्मिन् सन्दर्भे वयं चर्चां कुर्मः। ट ठ पुनश्च व ब श श एतेषां वर्णानां कथं वाक्ये प्रयोगः भविष्यति तस्मिन् विषये चर्चां कुर्मः। पुनश्च केचन द्वित्ववर्णाः सन्ति। यदा कदापि वयं शब्दं लिखामः, यथा उदाहरणनिमित्तं महत्त्वम् इति वदामि, अत्र त इति वर्णस्य वारद्वयम् आगच्छति अथवा एकवारं प्रयोगं भवति इत्यादि विषये अपि वयम् अस्मिन् सत्रे चर्चां कुर्मः। तर्हि पश्यामः कथं वयम् अस्माकं संस्कृतलेखनस्य वृद्धिं कुर्मः तस्मिन् विषये चर्चामपि जानीमः। अद्य सायंकाले एव एकस्मिन् सत्रे वयं पुनः संस्कृतव्याकरणसम्बन्धीय विषयमपि पश्यामः, यत्र प्रत्ययसन्दर्भे वयं चर्चां कुर्मः। 8 सत्रम् अस्ति। यदि भवन्तः न जानन्ति तर्हि लिङ्क् इदानीमपि तत्र उपलब्धः अस्ति, गत्वा द्रष्टुम् अर्हन्ति। सामान्यरूपेण इदानीं वयं पश्यामः, द्वित्वं विषये सामान्यरूपेण पश्यामः। लेखनकाले किं भवति, केषुचित् स्थानेषु वर्णानां द्विवारं लेखनं भवति। एतादृशाः बहवः वर्णाः सन्ति, येषां वर्णानां किं भवति, वारद्वयं लेखनं भवति, किन्तु उच्चारणकाले तेषां कदाचित् द्वित्वं न भवति। तथापि तेषां वर्णानां वारद्वयम् एव लेखनीयं। यथा महत्त्वम् इति अत्र एकः वर्णः अस्ति, शब्दः अस्ति महत्त्वम् इति। यदा कदापि वयं वदामः महत्त्वम् इति वदामः, किन्तु लेखनकाले किं भवति, एवमपि केचन लिखन्ति, महत्त्वम् इति एवमपि केचन जनाः लिखन्ति, किन्तु केवलम् एकवारं यदि अत्र त स्थापयामः तर्हि तत् किं भवति, अशुद्धं भवति। अतः महत्त्वं शुद्धं किम् अस्ति, एतद् भवति महत्त्वं। महत् प्लस् त्वं महत्त्वम्। अत्र पश्यन्तु, तावर्ण पुनश्च त्वम् उभयोः मेलनं भूत्वा एव बडता भवति। अतः महत्त्वम् एव शुद्धं भवति, एवम् अस्माकं लेखनीयम्। अग्रिमवर्णः अपि पश्यन्तु, शत्वम्। अनेकत्र अहं दृष्टवान् शत्वम् एवं प्रकारेण लिखितम् अस्ति, किन्तु अनेकेषु पुस्तकेषु एवं लिखितम् अस्ति, किन्तु एतत् अशुद्धं भवति। सत्वं किं शुद्धं भवति, सत् युक्तत्वं शत्वम् एतत् शुद्धं भवति। सत् युक्तत्वम् एतद् वर्णद्वय पदद्वयस्य मेलनेन सत्वम् इति पदं शुद्धं भवति। केवलं वयं सत्वम् इति वदामः एव, तत्र कथनकाले एकमेव त आगच्छति, किन्तु लेखनकाले तकार वारद्वयम् आगच्छति, अतः सत्वम् इति शुद्धं भवति। तथैव अग्रिमः शब्दः वर्तते उज्ज्वलः इति। उज्ज्वलः इति यदा वदामः तदा उज्ज्वल एकवारमेव जकारस्य उच्चारणं भवति, उज्ज्वलः इति, किन्तु एतत् अशुद्धं भवति। यदा लिखामः तदा कथं लिखामः, उज्ज्वलः, उत्युक्तज्वलः उज्ज्वलः इति भवति। अत्र जकार वारद्वयम् आगच्छति, जकारस्य द्वित्वं भवति, अतः शुद्धं भवति उज्ज्वलः इति। अतः सामान्यरूपेण भवन्तः ज्ञातवन्तः महत्त्वं, सत्वं पुनश्च उज्ज्वल एतेषां पदानां कथं वाक्यव्यवहारः करणीयः, कथं लेखनीयः। इतोपि केचन शब्दाः सन्ति, तेषाम् अपि किञ्चित् वयं सामान्यरूपेण पश्यामः। पाश्चात्यः, पाश्चात्य इति अपि भवन्तः द्रष्टुम् अर्हन्ति, पुस्तकेषु एवं भवति, किन्तु एतत् अशुद्धं भवति। शुद्धं किं भवति, पाश्चात्य तकारस्य वारद्वयं प्रयोगः भवति। तकारस्य किं भवति, अत्र वारद्वयं प्रयोगः भवति, पाश्चात्यः एवं भवति। त हलन्त पुनश्च त हलन्त अनन्तरं यकार आगच्छति, पाश्चात्य। तथैव तज्ञः, तज्ञः प्रायतः सर्वत्र एवमेव लिखितं भवति, किन्तु एतस्य शुद्धं भवति तज्ञः इति। तथैव कित्वं, कित्युक्तत्वं कित्वम् एतत् शुद्धं भवति। एवमपि बहुत्र लिखितः सन्ति, किन्तु एतत् अशुद्धं भवति। कित्वं तकारस्य द्वित्वं भवति, वारद्वयमेव तकार आगच्छति। विपत्तिः, विपत्ति इति अपि अनेकेषु भाषासु अपि लिखन्ति, बहुत्र एवं लिखन्ति, किन्तु एतस्य शुद्धं रूपं भवति विपत्तिः इति। कदाचित् चयनपरीक्षासु अपि एतादृशाः प्रश्नाः भवितुम् अर्हन्ति, अतः एतत् सत्रं भवन्तः अन्यमित्रैः साकम् अपि
शेर् कर्तुम् अर्हन्ति, येन सर्वे अपि एतस्य लाभं प्राप्तुम् अर्हन्ति। विपत्तिः वारद्वयं तकारस्य प्रयोगः भवति। तथैव व्युत्पत्तिः शब्दः अस्ति, व्युत्पत्तिः अत्रापि पश्यतु तकारस्य वारद्वयं प्रयोगः भवति। त हलन्त त, व्युत्पत्तिः अनन्तरम् इकार आगच्छति, अतः अत्रापि शुद्धं भवति व्युत्पत्तिः। एवं प्रायतः लिखन्ति किन्तु एतद् अशुद्धं भवति, शुद्धम् एतदेव वर्तते। रङ्गवल्लिः इति अग्रिमः अस्ति रङ्गवल्ली इति, किन्तु शुद्धं रूपं भवति रङ्गवल्ली। अग्रिमः शब्दः अस्ति शुद्ध्यार्थं, शुद्ध्यार्थम् एवं लिखन्ति किन्तु एतद् अशुद्धं भवति, एते सर्वे अशुद्धाः वर्तन्ते। शुद्ध्यार्थं, शुद्ध्यार्थं कथं भवति? शुद्धियुक्त अर्थम्, अत्र अर्थात् अभवत् भ्रमवशात्, शुद्धियुक्त अर्थं शुद्ध्यार्थम्। अतः शुद्धि अनन्तरम् इकार अस्ति, इकारात् परं यदि अकार आगच्छति तर्हि इकारस्य यवर्णरूपेण परिवर्तनं भवति। इको यणाचि सूत्रानुसारेण शुद्धि, अत्र इकार अस्ति, परवर्ती वर्ण अ अस्ति, इको यणाचि सूत्रानुसारेण यकार आदेशः भवति, अनन्तरं यकारस्य अपि तत्र प्रयोगः भवति। अर्थात् शुद्ध्यर्थम् अत्र द ध उभयस्य प्रयोगः भवति, किन्तु बहुत्र एवं लिखन्ति किन्तु एतद् अशुद्धं भवति। तथैव अग्रिमे अस्ति उत्पत्त्यर्थे, कथनकाले एतद् वक्तुम् अर्हन्ति उत्पत्त्यर्थे इति, किन्तु शुद्धं किम् अस्ति? उत्पत्त्यर्थे, उत्पत्तियुक्त अर्थे, अर्थात् उत्पत्ति इत्यत्र इकार अस्ति, अनन्तरम् अकार अस्ति, इको यणाचि सूत्रानुसारेण किं भवति? उत्पत्त्यर्थे, उत्पत्ति तकारस्य वारद्वयमेव अस्ति, अतः उत्पत्त्यर्थे एतदेव शुद्धं भवति, तकारस्य वारद्वयं प्रयोगो भवति। एतस्य बहु अत्यन्तं महत्त्वपूर्णं भवति। यदा कदा वयं संस्कृतभाषायां लिखामः, महाविद्यालयस्तरीयः भवन्तु, विद्यालयस्तरीयः, विश्वविद्यालयस्तरीयः, सर्वेषां कृते एव अत्यन्तं महत्त्वपूर्णं वर्तते। अतः यावत् सम्भवति एतद् अन्यैः साकं वयं शेर् कर्तुम् अर्हामः। अग्रे अस्ति इतोपि कश्चन महत्त्वपूर्णः अंशः, टकारस्थाने ठकार अथवा ठकारस्थाने टकारस्य प्रयोगः। बहुत्र वयं पश्यामः तत्र किं भवति? टकारस्थाने ठकार ठ इति वर्णस्य प्रयोगं कुर्वन्ति, यथा ट इति वर्णस्य स्थाने ठ इति वर्णस्य प्रयोगः भवति, कुत्रचित् ठ इति स्थाने ट इति वर्णस्य प्रयोगः भवति। एतस्य शुद्धं किम् अस्ति तदेकवारं पश्यामः। अत्र लिखितः अस्ति श्लिष्टः इति, श्लिष्टः इति लिखितम् अस्ति, किन्तु एतस्य शुद्धं रूपं भवति श्लिष्ठः इति। श्लिष्टः अशुद्धं भवति, शुद्धमस्ति श्लिष्टः, श्लिष्ठः इति आगच्छति। तथैव मिष्ठान्नम् इति वदन्ति, अनेकत्र वदन्ति, अनेकेषु प्रान्तेषु अपि वदन्ति, अनेकप्रान्तेषु वदन्ति मिष्ठान्नम् इति, किन्तु मिष्ठान्नं न भवति, मिष्ठान्नं टकार आगच्छति, मिष्टान्नं, मिष्ठ प्लस् अन्नं मधुरान्नम् इति भवति। अग्रे पश्यामः। तथैव टकारयुक्त अन्य एकः पदः अस्ति घनिष्ठः इति। एतादृशः प्रयोगः प्रायतः अनेकेषु स्थानेषु तु न दृश्यते एव, किन्तु घनिष्ठः इति एव सर्वत्र प्रयोगः भवति। तथापि केचन घनिष्ठ इति लिखन्ति, न लिखन्ति इति न, सर्वत्र ठ न लिखन्ति, केषुचित् स्थानेषु घनिष्ठ इति अपि लिखन्ति। अतः अत्रापि अस्माकं किञ्चित् ध्यानं दातव्यम्। अर्थात् यदा कदापि वयं पाठयामः छात्रान् अथवा बोधयामः, तस्मिन् काले ट पुनश्च ठ उभयोः किञ्चित् भेदं प्रदर्श्य एव पाठनीयम्। अग्रे किञ्चित् गच्छामः। तथैव विशिष्ट इति अपि केचन वदन्ति, वसिष्ठ इतितः विशिष्ट इति वदन्ति, विशिष्ट, किन्तु विशिष्ट अशुद्धं भवति, तत्र शुद्धं भवति विशिष्टः इति। तथैव निष्ठा इति अपि बहुत्र दृश्यते, निष्ठा इति अशुद्धं भवति, निष्ठा इति शुद्धं भवति। निष्ठा, कार्येषु निष्ठा अस्ति। एकस्य एकस्य वाक्यस्य अपि वयं प्रयोगं कृत्वा पश्यामः, अनन्तरम् अन्यस्मिन् सत्रे पश्यामः, इदानीं न पश्यामः। तथैव अग्रिमसत्रे कदाचित् यदि सम्भवति चेत् तत्र वयं प्रत्येकस्य वाक्यस्य व्यवहारम् अपि कुर्मः। शब्दस्य अभीष्टः, अभीष्टः तु नास्ति, अभीष्ट, अभीष्टदेवतां स्मर, पञ्चतन्त्रे दृश्यते, अभीष्ट इति शुद्धं भवति। अतः प्रत्येकस्य वर्णस्य शुद्धरूपम् अत्र अहं संस्थापितवान्, भवन्तः द्रष्टुम् अर्हन्ति। इतोपि एतस्य यदि भवन्तः PDF इच्छन्ति तर्हि भवन्तः टेलिग्राम चैनल मध्ये प्रविशन्तु, तत्र लिंक डिस्क्रिप्शन मध्ये वर्तते एव। पुनश्च केचन नासिकव्यञ्जनानाम् अशुद्ध
अर्थात नासिकव्यञ्जना के सन्ति व न्य अण न व एते पञ्च नासिकवर्णाः सन्ति अर्थात नासिकातः एते वर्णानाम् उच्चारणं भवति। एतेषामपि प्रयोगकाले केषुचित् स्थानेषु अशुद्धता दृश्यते। एकः प्रारम्भिकसमये अस्ति संख्या इति अपि पुराकालपुस्तकेषु दृश्यते, किन्तु एतस्य शुद्धं भवति संख्या, अत्र अनुस्वारः आगच्छति न तु चन्द्रबिन्दु। अग्रे तथैव अन्य एकमस्ति किरणम् इति, किन्तु शुद्धं भवति किरणम्। अत्र नकारस्य परिवर्तनं भवति णकारे, किरणम् इति नास्ति, किरणम् अशुद्धं भवति, किरणम् इति भवति। वदामः कुत्रचित् किरणम् इति, किरण् इति वदामः, किन्तु शुद्धं भवति किरण। तथैव रङ्गभूमिः, रङ्गभूमिः, रङ्गभूमिः यदि एवं वयं लिखामः व इत्यस्य स्थाने यदि वयम् अनुस्वारः दद्मः तर्हि तत्र अशुद्धं भवति। अतः अत्र वकारस्य स्थाने व इति वर्णस्य स्थाने अनुस्वारस्य यदि वयं प्रयोगं कुर्मः तत्र अशुद्धतां भवति। अत्र अनुस्वारस्य प्रयोगं न कृत्वा रङ्गभूमिः इत्येवं लेखनीयम्। अग्रिमः अस्ति रामायणम्। अत्रापि जनानां तु तथा संशयः न भवति, यतोहि एतत् तु प्रायः लोके प्रयोगः दृश्यते, अतः अत्र तथा अशुद्धता न भवति। अतः रामायणं तथापि न लेखनीयम्, णत्वविधिसूत्रानुसारं रामायणम् इति लेखनीयम्। अग्रे तथैव अस्ति प्राणम् इति। प्राणम् इति केचन जनाः वदन्ति, किन्तु प्राणम् इति न, लोके तु दृश्यते एव, प्राणम् इति जनाः वदन्ति एव, अतः शुद्धं प्राणम् एव भवति, न तु पानम् एव, प्राणम् इति। प्राणायामं, प्राणायामं तदेव तथैव अस्ति। अतः एते केचन अत्यन्तं महत्त्वपूर्णाः आसन्। ये खलु ये वर्णानां खलु नासिकातः उच्चारणं भवति, तेषां प्रयोगकाले अपि अस्माकं किञ्चित् ध्यानं दातव्यं। रङ्गभूमिः कश्चन अत्यन्तं महत्त्वपूर्णः अस्ति। रङ्गभूमिः सर्वदा एवं लेखनीयं, न तु रङ्गभूमिः एवं कदाचित्। अग्रे पश्यामः बकार पुनश्च वकारवर्णस्य उच्चारणस्थाने केचन अशुद्धताः। पश्यन्तु, प्रारम्भिकसमये एकमेकं पदम् अहं दर्शयामि। वाणी, बाणी। ममापि एतद् कथनकाले कदाचित् अशुद्धता भवति एव। बाणी एवं तु लेखनीयं न, अत्र बाणी इति एवं लेखनीयं। तथैव वृष्टि इति न, वृष्टिः इति लेखनीयः। विवेकः, विवेकः। तथैव वनोत्सवः, वनोत्सवः। विद्यालयः। एवं केचन सामान्य अशुद्धताः आसन्। लेखनकाले, कथनकाले कदाचित् संशयः भवति चेत् समस्या नास्ति, किन्तु लेखनकाले सर्वदा एतेषु विषयेषु ध्यानम् अस्माकं दातव्यम्। एवं केचन अपि लिखन्ति बालकः इति। अहमपि पूर्वम् एवं लिखन् आसम्, किन्तु एतद् अशुद्धं भवति। शुद्धं किमस्ति? एतत् शुद्धं भवति। अतः अत्र सर्वेषाम् अस्माकं ध्यानं दातव्यं लेखनकाले। केचन सामान्य उच्चारणे अशुद्धकाले अपि केचन अशुद्धता भवन्ति। तादृशापि केचन वर्णाः सन्ति, केचन शब्दाः सन्ति। यदि एकमपि तत्र वयं सामान्यम् अशुद्धतां कुर्मः तर्हि सम्पूर्ण अर्थस्य अनर्थः भवति एव। यथा आधीनः इति, आधीन इति अशुद्धं भवति, तत्र अधीनः भवति। सुयुक्त अधीनः, स्वाधीनः इति भवति। अतः अत्रापि अस्माकं ध्यानं दातव्यम्। अधीनः इति शुद्धं भवति, न तु आधीनः इति। अग्रे अस्ति हस्ताक्षेपः। हस्ताक्षेपः अशुद्धं भवति, हस्तक्षेपः शुद्धं भवति। अग्रे अस्ति आजादी। अजादी इति वदन्ति, अजादी, अजादी इति नास्ति, आजादी इति भवति। आजादी इति शुद्धं भवति। तथैव अग्रिमपदः शब्दः अस्ति अलौकिकः। अलौकिक इति वदन्ति, कुत्रचित् प्रयोगः अपि भवति, किन्तु शुद्धं भवति अलौकिकः। अलौकिकदृष्टिः अस्ति इति एकं वाक्यं भवति, तस्य अलौकिकदृष्टिः अस्ति इति। गतिः, गति दीर्घैकारान्त नास्ति, गतिः भवति हर्षैकारान्त, मतिवत् एव चलति गतिः अपि। एते केचन विषयाः आसन्। इतोपि केचन सन्ति, यथा मुनि। उच्चारणं तु मुनि इति वदामः, किन्तु लेखनकाले शुद्धं किं भवति? विसर्गस्य आगमनं भवति, मुनि इति। तथा व्यक्ति शुद्धं भवति व्यक्तिः इति। व्यक्ति इति वदामः वयं, किन्तु लेखनकाले सर्वदा हर्षैकारः आगच्छति, पुनश्च विसर्गस्य एव आगमनं भवति। वृद्धि,
वदामः वृद्धिः इति, किन्तु लेखनकाले सर्वदा विसर्ग एव आगच्छति। कवि शुद्धं कविः इति अस्ति। तथैव पूर्णं विषयः अस्ति, पूर्णम् इति वदामः, किन्तु पूर्णम् इति दीर्घोकार एव आगच्छति। सर्वदा अत्रापि ध्यानं दातव्यं, पूर्णं दीर्घोकार एव भवेत्। तथैव आशीर्वादः इति, आशीर्वादः, आशीर्वादमध्ये आशीर्मध्ये किं दीर्घैकार एव आगच्छति, हर्षैकार नास्ति। एतेषु विषयेषु किञ्चित् ध्यानं दातव्यं। परीक्षासु अपि प्रश्नः अपि आगच्छति, आशीर्वादशुद्धं किम् अस्ति, पूर्णं शुद्धं किम् अस्ति। यतोहि मुनि, व्यक्ति, बुद्धि, कवि एते तु लोके प्रयोगः दृश्यते, वाक्येषु प्रयोगः भवति, किन्तु पूर्णम्, आशीर्वादः एतादृशानां पदानां तथा लोके प्रयोगः न दृश्यते। अतः अत्र अस्माकं किञ्चित् ध्यानं दातव्यम् एतेषु विषयेषु एव। साधुः वदामः, साधु इति दीर्घोकार उच्चारणं भवति, किन्तु साधु शुद्धं भवति। पीताम्बरः प्रायतः अशुद्धं भवति, सर्वत्र अशुद्धं भवति, प्रायतः जनाः एवं लिखन्ति एव पीताम्बर इति, किन्तु शुद्धम् एतस्य भवति पीताम्बर। पिता प्लस् अम्बर, पित प्लस् अम्बर, पीताम्बरः इति भवति। तथैव निरोगः, निरोगः दीर्घैकार एव आगच्छति, नि मध्ये हर्षे नास्ति। अतः किञ्चित् अधिकतया अस्माकं ध्यानं दातव्यं। यथा पूर्णम्, आशीर्वादः, साधु, पीताम्बरः, निरोगः एतेषु विषयेषु अस्माकं किञ्चित् अधिकतया ध्यानं दातव्यं। यतोहि परीक्षासु अपि शुद्धता अशुद्धता विषये प्रश्नः यदा आगच्छति तादृशः प्रश्नाः एव तत्र भवन्ति। पुनश्च स, पुनश्च तालव्यस, मूर्ध दन्त्यस एतयोः प्रयोगः कथं भवति। प्रायतः तु अशोकः एवं न लिखन्ति, अशोकः इति कदाचित् उच्चारणं भवति चेत् तथापि अशोकः तालव्यसकारस्य एव प्रयोगः करणीयः एव। आदर्शः दन्त्यसस्य कदाचित् आगमनं भवति उच्चारणकाले, तथापि आदर्शः तालव्यसस्य एव व्यवहारः भवेत्। प्रशासनं, प्रशासनम् इति किम् अस्ति, कदाचित् अस्माकं कथनकाले प्रारम्भिकसमये दन्त्यस तदनु तालव्यसकारस्य प्रयोगः भवति, किन्तु लेखनकाले किम् अस्माकं ध्यानं दातव्यं, प्रारम्भिकसमये तालव्यस तदनु दन्त्यसस्य प्रयोगः भवेत् एव। अग्रे पुनश्च अस्ति नाशः इति, नाशः अत्र शुद्धं भवति, एतत् प्रथमः एव भवति, तालव्यसकार एव शुद्धं भवति। देशी अत्र शुद्धं भवति, तालव्यसकार एव शुद्धं भवति। उच्चारणकाले कदाचित् दन्त्यसस्य प्रयोगः भवेत् एव, किन्तु लेखनकाले सर्वदा अस्माकं तालव्यसकारस्य एव प्रयोगः भवेत् एव। तथैव इतोपि केचन शब्दाः सन्ति, तेषामपि किञ्चित् वयं सामान्यरूपेण चर्चां कुर्मः। नमस्कारः, नमस्कारः तु प्रायः सर्वत्र एवमेव लिखन्ति, शुद्धमेव अस्ति एतत्। संशयः, संशयः इति लेखनकाले किं भवति, संशयः प्रायः तत्र तालव्यसकारस्य आगमनं न भवति मुखे, तथापि तालव्यसकारस्य एव प्रयोगः करणीयः। प्रशंसा अत्रापि तथैव तालव्यसकारस्य प्रयोगः, किन्तु प्रसाद, प्रसादकथनकाले कदाचित् तालव्यसकारः आगच्छति, किन्तु अत्र दन्तस्य प्रयोगः करणीयः। तथैव शासनं, सकार सकार अर्थात् तालव्यसकार पुनश्च दन्त्यसकार उभयोस्य एकस्मिन् स्थाने अस्ति, अतः उभयस्य उच्चारणं समानरूपेण भवति, किन्तु शुद्धं भवति शासनम्, एतदेव शुद्धं भवति। परीक्षा, परीक्षा हर्षैकार तु नास्ति एव, परीक्षा दीर्घैकार एव भवति। पशु दीर्घ उच्चारणं भवेत् कदाचित्, किन्तु शुद्धं किं भवति, पशुः इति। तथैव कृपालुः इति उच्चारणे दीर्घो कदाचित् स्यात्, किन्तु सम्यक् एतस्य भवति कृपालुः इति। अतः एते केचन अत्यन्तं महत्त्वपूर्णाः शब्दाः आसन्, येषां प्रयोगः लोके अपि भवति, किन्तु अशुद्धरूपेण अपि केषुचित् स्थानेषु लिखितं भवति। यस्मात् कारणात् अस्माकमपि लेखनकाले बहुत्र दोषाः भवन्ति। अतः आशा करोमि भवन्तः अपि एतत् सत्रं सम्यक् रूपेण अध्ययनं कृतवन्तः, अग्रे अपि भवन्तः एतादृशान् अशुद्धतां न करिष्यन्ति इति विचिन्त्य अत्रैव अद्यतनं सत्रं समापयामि। जयतु संस्कृतं, जयतु भारतं। धन्यवादः मित्राणि।